श्रीमात्रे नमः। ओम श्री गुरुभ्यो नमः। श्री सौंदर्य लहरी। श्लोक नंबर 21। तडिल्लेका तन्वीं तपन शशि वैश्वानरमयीं निशन्नां शन्नां आभ्युपरि कमलानां तव कलां महापद्माडव्यां मृतितमलमायेन मनसा महान्तः पश्यन्तस्तदति परमानन्दलहरीम्। तडिल्लेका तन्वीं तपन शशि वैश्वानरमयीं निशन्नां शन्नां आभ्युपरि कमलानां तव कलां महापद्माडव्यां मृतितमलमायेन मनसा महान्तः पश्यन्तस्तदति परमानन्दलहरीम्। तडिल्लेका तन्वीं तपन शशि वैश्वानरमयीं निशन्नां शन्नां आभ्युपरि कमलानां तव कलां महापद्माडव्यां मृतितमलमायेन मनसा महान्तः पश्यन्तस्तदति परमानन्दलहरीम्। तडिल्लेका तन्वीं तपन शशि वैश्वानरमयीं निशन्नां शन्नां आभ्युपरि कमलानां तव कलां महापद्माडव्यां मृतितमलमायेन मनसा महान्तः पश्यन्तस्तदति परमानन्दलहरीम्। तडिल्लेका तन्वीं तपन शशि वैश्वानरमयीं निशन्नां शन्नां आभ्युपरि कमलानां तव कलां महापद्माडव्यां मृतितमलमायेन मनसा महान्तः पश्यन्तस्तदति परमानन्दलहरीम्।